केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। राष्ट्रीय संस्कृत संस्थानस्य शृङ्गेरी परिसरान्तर्गत मुक्तस्वाध्यायपीठस्य ध्वनिपाठे स्वागतं व्याहरामि। अद्य वयं साहित्यदर्पणस्य द्वितीयपरिच्छेदस्य प्रथमं ध्वनिपाठं शृणुमः। साहित्यदर्पणः ग्रन्थः अस्माभिः वर्षद्वयात् अधीयानः वर्तते। अतः तस्मिन् ग्रन्थे अस्माकं ज्ञानं किञ्चित् प्रमाणेन वा वर्तते एव। एतावत्पर्यन्तं साहित्यदर्पणस्य 6 परिच्छेदाः पठिताः। अवशिष्टाः 4 परिच्छेदाः इदानीं पठनीयाः विद्यन्ते। तत्रादौ द्वितीयः परिच्छेदः अस्माभिः पठनीयः। साहित्यदर्पणे तावत् विषयाणां निरूपणं क्रमेण प्रचलति इति भवन्तः जानन्ति एव। तत्र तावत् साहित्यदर्पणे काव्यस्वरूपं निर्णेतुं प्रयासः कृतः। तदनुसारेण प्रथमे एव परिच्छेदे काव्यलक्षणमपि उक्तं। किं तत् काव्यलक्षणं? वाक्यं रसात्मकं काव्यम् इति। लक्षणे तावत् पदत्रयं वर्तते। वाक्यम् इति, रसात्मकम् इति, काव्यम् इति। तर्हि त्रयाणाम् अपि पदानां ज्ञानम् आवश्यकम्। वाक्यम् इत्युक्ते कश्चन लघुविषयः न भवति। बहवः विषयाः वाक्ये अन्तर्गताः भवन्ति। तद्वक्तुम् एव द्वितीयः परिच्छेदः आरब्धः विश्वनाथेन। नैयायिकैः अपि वाक्यस्य लक्षणम् उक्तं वर्तते। नैयायिकाः इत्युक्ते ये न्यायशास्त्रपण्डिताः सन्ति, न्यायशास्त्रज्ञाः सन्ति, ते तैः अपि वाक्यस्य लक्षणम् उक्तं वर्तते। वैयाकरणैः वाक्यस्य लक्षणम् उक्तम् एकतिङ्गवाक्यम् इति। ये मीमांसकैः अपि वाक्यविषये विमर्शः क्रियते। एवं बहुषु शास्त्रेषु वाक्यस्य विषये विमर्शः प्रवृत्तः। तत्र अस्माकं साहित्यशास्त्रेपि वाक्यविषयकः विमर्शः किमर्थं प्रवृत्तः इत्यपि अस्माभिः ज्ञातव्यम्। वयं तु सामान्यतया जानीमः, सामान्यतया अस्माकं परिचयः अस्ति, वाच्यार्थः, लक्ष्यार्थः, व्यङ्ग्यार्थः इति भवति। तत्र काव्ये प्रधानः अर्थः कः? व्यङ्ग्यार्थः एव। तत्र संशयः एव नास्ति। सर्वेषाम् आलङ्कारिकाणां, सर्वेषाम् अर्वाचीनानाम् आलङ्कारिकाणां तत्र सम्मतिः अस्ति एव। एषः व्यङ्ग्यार्थः कः इति ज्ञातव्यः चेत् आदौ तावत् अर्थः कः, शब्दः कः, तत्र पुनः वाच्यार्थः कः, लक्ष्यार्थः कः, वाच्यार्थलक्ष्यार्थयोः व्यङ्ग्यार्थः कथं भिन्नः इति सर्वं ज्ञातव्यं भवति। तदर्थं वाक्यस्य परिज्ञानं भवेदेव। अतः साहित्यशास्त्रीयग्रन्थेषु वाक्यस्य विषये अपि विश्लेषणं क्रियते, विमर्शनं क्रियते। काव्यप्रकाशेऽपि कृतं, रसगङ्गाधरेऽपि कृतं, साहित्यदर्पणेऽपि कृतं। सम्प्रति साहित्यदर्पणे वाक्यस्य विश्लेषणं कथं कृतम् इति अस्माभिः द्वितीयपरिच्छेदे द्रष्टव्यम् अस्ति। अस्तु तर्हि इदानीं ग्रन्थपङ्क्तिम् एव पश्यामः आदितः। वाक्यं स्याद् योग्यताकाङ्क्षा सत्ययुक्तः
पदोच्चयः। अत्र सम्यक्तया पठनीयं। वाक्यं स्यात् योग्यताकाङ्क्षासक्तियुक्त आसक्तियुक्ता इति। आसक्तिः भिन्ना, अत्र आसक्तियुक्तः पदोच्चयः। वाक्यं स्यात् योग्यताकाङ्क्षासक्तियुक्तः पदोच्चयः इति। पदोच्चयः इत्यस्य पदसमूहः इत्यर्थः। पदं किम् इत्यग्रे पठ्यते। सामान्यतया पदम् इत्युक्ते अक्षराणां समूहः। तत्रापि अक्षराणि कीदृशानि भवेयुः इत्यपि नियमः अस्ति। तद्वयम् अस्मिन्नेव परिच्छेदे अग्रे पठिष्यामः। अतः तादृशानां पदानां समूहः, द्वयोः अधिकानां वा पदानां समूहः वाक्यं भवति। पुनः सः पदानां समूहः कीदृशः स्यात्? एवमेव बहूनि पदानि भवन्ति चेत् तद् वाक्यम् इति वक्तुं न शक्यते। तत्र योग्यता, आकाङ्क्षा, आसक्तिः इति अंशत्रयं नियमेन भवेत्। योग्यता नास्ति चेत् वाक्यं न भवति, आकाङ्क्षा नास्ति चेत् वाक्यं न भवति, आसक्तिः नास्ति चेत् वाक्यं न भवति। एवं यस्मिन् पदसमूहे योग्यता, आकाङ्क्षा, आसक्तिः इति अंशत्रयमपि विद्यते, सः पदसमूहः वाक्यम् इति कारिकायाः अथवा वाक्यलक्षणपङ्क्तेः अर्थः। मया इदानीं बहुवारम् उक्तं योग्यता, आकाङ्क्षा, आसक्तिः इति। तर्हि का योग्यता? आकाङ्क्षायाः कः अर्थः? आसक्तिः नाम का? इदं सर्वमपि अस्माभिः ज्ञातव्यम् अस्ति। अतः ग्रन्थकारः आचार्यविश्वनाथः वृत्तौ इदं वर्णयति। पदार्थानां परस्परसम्बन्धे बाधाभावः योग्यता इति। तदेव उक्तं, योग्यता पदार्थानां परस्परसम्बन्धे बाधाभावः इति। पदार्थयोः इत्युक्ते पदे अर्थः भवति। द्वयोः पदार्थयोः परस्परं सम्बन्धः भवेत्। उदाहरणार्थं जलं पिबामि इति वदामि। तत्र जलम् इति कर्म, पिबामि इति क्रिया। एतावदवगच्छन्तु। जलं पिबामि इत्यनेन एषः नीरपानं करोति इत्यर्थः अस्माकं बुद्धौ गच्छति। किमर्थं? जलम् इति पदार्थस्य, पिबति इति पदार्थस्य च परस्परसम्बन्धः वर्तते। एतद्विषये अधिकं मास्तु, अग्रे ग्रन्थपङ्क्तिं पठामः। योग्यताभावेऽपि पदोच्चयस्य वाक्यत्वे वह्निना सिञ्चति इत्यादीनामपि वाक्यत्वं स्यात् इति। कुत्रचिद्वाक्ये योग्यता नास्ति, द्वयोः पदार्थयोः परस्परसम्बन्धः नास्ति, तथापि तद् वाक्यं भवतु इति वयं वदामः चेत् किं वाक्यं भवति? वह्निना सिञ्चति इत्यपि वाक्यं भवति। वह्निः इत्युक्ते अग्निः। अग्निना सेकः, सिञ्चनं कर्तुं शक्यते वा? द्रववस्तु किमपि अस्ति चेत् वयं सिञ्चनं कर्तुं शक्नुमः, परन्तु वह्निः इति जलवस्तु न। वह्निना सिञ्चनं कर्तुं न शक्नुमः। अतः वह्निना सिञ्चति इत्येतद् वाक्यम् इति कोऽपि विवेकी न अङ्गीकरोति। किमर्थं? तस्मिन् वाक्ये का नास्ति? योग्यता नास्ति। वह्नेः सिञ्चनक्रियायाः च परस्परसम्बन्धः नास्ति। यथा जलस्य पानक्रियायाः च परस्परसम्बन्धः दर्शितः मया, तथा सम्बन्धः अग्नेः सिञ्चनक्रियायाः च नास्ति।
अतः वह्निना सिञ्चति इत्येतद् वाक्यं न भवति। परीक्षायां कदाचित् एवमपि पृच्छते किं वह्निना सिञ्चति इतीदं किमर्थं वाक्यं भवितुं न अर्हति। तदानीं किम् उत्तरं लेखनीयम्? अस्मिन् वाक्ये योग्यता नास्ति इति कारणतः वह्निना सिञ्चति इति वाक्यं भवितुं नार्हति इति। अस्तु, योग्यता तु अस्माभिः ज्ञाता, केवलं योग्यता अस्ति चेत् वाक्यं भवति इति न उक्तम्। इतोपि अंशद्वयम् उक्तं। किं तद्? आकाङ्क्षा, आसक्तिः। इदानीम् आकाङ्क्षां पश्यामः। का आकाङ्क्षा? आकाङ्क्षा प्रतीतिपर्यवसानविरहः स च श्रोतुः जिज्ञासारूपः इत्युक्तम्। प्रतीतिपर्यवसानविरहः। प्रतीतिः शब्दार्थज्ञानम्। एकं शब्दं शृणुमः चेत् अर्थज्ञानं भवति। एवं बहून् शब्दान् शृणुमः चेत् अर्थज्ञानं भवति। सा प्रतीतिः, प्रतीतिपर्यवसानम्। इदानीं पर्यवसानं गच्छति प्रतीति। पर्यवसानम् इत्युक्ते अन्वयबोधः भवति। शृण्वन्तु श्रद्धया, ज्ञायते। पूर्वतनमेव वाक्यं स्वीकुर्मः। जलं पिबति इति वाक्यम् अस्ति, अथवा अहं जलं पिबामि इति वाक्यम् अस्ति। अत्र त्रीणि पदानि सन्ति। अहं जलं पिबामि इति। प्रत्येकं पदस्य भिन्नः भिन्नः अर्थः अस्ति। सः अर्थः अस्माभिः अवगतः, सा एव प्रतीतिः। तस्य पर्यवसानमपि जातं। किमर्थम्? अहं जलं पिबामि इति वाक्यं भवन्तः शृण्वन्ति चेत् भवतां मनसि पुनः प्रश्नः नोदेति। कः जलं पिबति? अहं जलं पिबामि। त्वं किं पिबसि? त्वं जलं पिबसि। त्वं जलं किं करोषि? अहं जलं पिबामि इति। पश्यतु, साधारणतया उक्तम्। एवं यत्किमपि प्रश्नं पृच्छामः चेदपि उत्तरं भवति। एतस्य प्रतीतिपर्यवसानस्य विरहः, अभावः कुत्र वर्तते? वाक्येन पदोच्चये कुत्र वर्तते? तत्तु वाक्यं भवितुं नार्हति। यथा उदाहरणं ग्रन्थे एव दत्तं। गौः शुक्लश्च लोडित्थः इति। गौः, तस्य पदस्य अर्थः ज्ञातः। शुक्लः, पश्यतु, तत्र परस्परसम्बन्धः वर्तते। गौः शुक्लः, योग्यताभावः नास्ति। शुक्लः गौः भवति खलु। गौः इत्युक्ते पुल्लिङ्गेपि पदम् अस्ति, स्त्रीलिङ्गेपि अस्ति। गौः धेनुः अपि भवति, वृषभः अपि भवति। गौः शुक्लः, योग्यता तु अस्ति। गौः शुक्लश्च लोडित्थः। डित्थः इति कस्यचन नाम। यथा रामः, सोमः इति वा, तथा डित्थः। डित्थः इत्यस्यापि अर्थः अस्ति, चल इत्यस्यापि अर्थः अस्ति। परन्तु शुक्लः गौः किं करोति? खादति वा, चरति वा, क्षीरं ददाति वा, वत्सस्य लालनं पोषणं करोति वा? किमपि नास्ति। अतः गौः शुक्लश्च लोडित्थः इति पदानां समूहः वाक्यं भवितुं नार्हति। तत्र किं नास्ति? उक्तेषु त्रिषु अंशेषु आकाङ्क्षा नास्ति इति कारणतः गौः शुक्लश्च लोडित्थः इति पदसमूहः वाक्यं भवितुं नार्हति। अग्रे उक्तम् अंशद्वयं जातम्, इतोपि एकः अंशः अवशिष्टः। आसक्तिः इति तृतीयः अंशः वाक्यं स्यात्।
योग्यताकांक्षा सत्तियुक्तः पदोच्चयः आसक्तिः इति तृतीयं पदम्। आसक्तेः लक्षणं किं? सम्यक् शृण्वन्तु। आसक्तिः न आसक्तिः। आसक्तिः बुद्ध्यविच्छेदः इति। विच्छेदो नाम बहुकालस्य अन्तरायः, मध्ये बहुकालः याप्यते चेत् विच्छेदः इत्युच्यते। बुद्ध्यविच्छेदः। वाक्ये पदानां मध्ये महान् कालः व्यतीतः न स्यात्। तर्हि यदि आसक्त्याः अभावे अपि पदसमूहः वाक्यं भवति इति वदामः चेत् कः दोषः भवति? इदं बहु सरलम् अस्ति। सामान्यतया चिन्तयामः चेत् ज्ञायते। इदानीम् अहं वदामि किञ्चन नाम देवदत्तः इति। अस्तु, देवदत्तः इति उक्त्वा भोजनं करोमि, शयनं करोमि, स्नानं करोमि, तदनन्तरं पुनः शयनं करोमि, श्वः उत्तिष्ठामि, श्वः उत्थाय वदामि गच्छति इति। किं भवन्तः तेन अर्थं ग्रहीतुं शक्नुवन्ति वा? नास्ति। ह्यः उक्तं तु विस्मृतं भवति वा? अथवा एतत् सम्बद्धमे स्मृतौ अस्ति चेदपि यः देवदत्तः इति उक्तवान् इदानीं गच्छति इति वदति, अतः देवदत्त इति पदस्य गच्छति इति पदस्य च सम्बन्धः अस्ति इति भवन्तः चिन्तयितुं शक्नुवन्ति वा? नास्ति किल। अतः द्वयोः पदयोः उच्चारणे महान् कालः अतीतः न स्यात्। झटित्येव उच्चारणं कुर्यात् देवदत्तः गच्छति। अत एव ग्रन्थपङ्क्तौ उक्तम् असत्यभावेऽपि वाक्यत्वे इदानीम् उच्चारितस्य देवदत्तशब्दस्य दिनान्तरोच्चारितेन गच्छति इति पदेन सङ्गतिः स्यात्, परन्तु सङ्गतिः न भवति इति मम वाक्यं। परन्तु सङ्गतिः न भवति इति सङ्गतिः स्यात्। एवं वाक्यम् इत्युक्ते किं? पदसमूहः। तस्मिन् पदसमूहे अंशत्रयं भवेत्। के ते त्रयः अंशाः? आकाङ्क्षा, आदितः एव वदामः यथा ग्रन्थे अस्ति तथा। योग्यता, आकाङ्क्षा, आसक्तिः इति। वृत्तौ अन्ते किञ्चन वाक्यम् अस्ति। तस्य कः अर्थः? तत् किञ्चित् वयं पश्यामः इदानीम्। आकाङ्क्षा योग्यतयोः आत्मार्थधर्मत्वेपि पदार्थधर्मत्वम् उपचारात् इति। तत्र आकाङ्क्षा श्रोतुः जिज्ञासारूपः इति अस्ति। इत्युक्ते यः शृणोति तस्मिन् खलु जिज्ञासा उत्पद्यते। इदानीं गौः इति शब्दम् एकः शृणोति चेत् तस्य मनसि उत्पद्यते जिज्ञासा। का जिज्ञासा? गौः किं करोति? खादति वा, चरति वा, दुग्धं ददाति वा इति। अतः आकाङ्क्षा कुत्र अस्ति? आत्मनि अस्ति। अतः एव उक्तम् आकाङ्क्षा योग्यतयोः आत्मार्थधर्मत्वेपि आत्मनि। श्रोतुः आत्मनि आकाङ्क्षा विद्यते। पुनः योग्यता कुत्र अस्ति? द्वयोः पदयोः सम्बन्धः। यदि अर्थः ज्ञायते चेदेव द्वयोः पदयोः सम्बन्धः भवति वा न वा इति वयं वक्तुं शक्नुमः। अर्थः न ज्ञायते चेत् वह्निना सिञ्चति, अस्तु भवतु, का चिन्ता। जलं खादति, अस्तु जलं खादतु, का चिन्ता इति वदामः। परन्तु अर्थं जानीमः इति कृत्वा एवं भवितुं नार्हति भोः, भवान् उन्मत्तः एव किमपि वदति इति वदामः। अतः योग्यता कुत्र तिष्ठति? पदोच्चये तिष्ठति वा नास्ति? अर्थे तिष्ठति। एवञ्च आकाङ्क्षा श्रोतुः आत्मनि तिष्ठति, योग्यता अर्थे तिष्ठति। तदा तथापि पदसमूहे योग्यता अस्ति, पदसमूहे आकाङ्क्षा अस्ति इत्युक्तं विश्वनाथेन। सः व्यवहारः उपचारात् इत्युक्तः। उपचारात् इत्युक्ते गौणः। विश्वनाथोऽपि जानाति किं योग्यता तु अर्थे अस्ति, आकाङ्क्षा तु आत्मनि अस्ति, परन्तु उक्तवान्
पदसमूहे इति किमर्थम् उक्तवान्? सामान्यतया एवं व्यवहारं कर्तुं शक्नुमः इति। उपचारात् इति, उपचारात् इत्युक्ते सादृश्यात् इत्यर्थः अवगन्तव्यः। पदसमूहे इति वदामः चेदपि तथा कापि महती हानिः न भवति इति कृत्वा सः किं वदति? आकांक्षा आसक्ति योग्यतायुक्तः पदसमूहः वाक्यम् इति। एवं साहित्यदर्पणे वाक्यलक्षणम् उक्तम्। पदसमूहः वाक्यम् इत्युक्तत्वात् पदलक्षणम् अपि अस्माभिः ज्ञातव्यं वर्तते। तत् किं पदलक्षणम् इति अग्रिमपाठे वयं शृणुमः। मधुरभाषा संस्कृतं, मृदुलभाषा संस्कृतं, मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्।